श्रीमदखिलमहामण्डलमण्डनधरणीधरमण्डलाकण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचल नारायणचलाञ्जनाचलादि शिखरिमालाकुलस्य नाथमुखबोधनिधि वीधिगुणसावर्णसत्त्वनिधि तत्त्वनिधि भक्तिगुणपूर्णश्रीशैलपूर्णगुणवशं वद परमपुरुष कृपापूरविभ्रमदतुङ्गशृङ्गगगन गलद्गगनगङ्गासमालिङ्गितस्य सीमातिगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रयसुरधामालयवनरामाय तवनसीमापरिवृत विशङ्कटतटनिरन्तरविजृम्भितभक्तिरस निर्जुरानन्तार्याहार्य प्रसवणाधारापूरविभ्रमदसलिलभरभरित महातटाकमण्डितस्य कलिकर्दममलिमर्दनकलित्योद्यमविलसद्यमनियमादिम मुनिगणनिषेव्यमानप्रत्यक्षीभवन्निजसलिल समज्जननमज्जननिखिलपापनाशन तीर्थाध्यासितस्य मुरारिसेवकजराधिपीडितविरार्तिजीवन निराशभूसुरभरातिसुन्दर सुराङ्गनारतिकराङ्गसौष्ठव कुमारताकृति कुमारतारकसमापनोदय धनोनपातक महापदामय विहापनोदित सकलभुवनविदित कुमारधाराभिधान तीर्थाधिष्ठितस्य धरणीतलगतसकलहतकलिलशुभसलिलगत बहुल विविधमलहति चतुररुचिरतरविलोकनामात्रविदलित विविध महापताकस्वामि पुष्करिणी समेतस्य बहुसङ्कटनरकावटपददुत्कटकलिकङ्कटकलतोष कलुषोद्भट जनपातकविनिपातकरुचिनाटककरहाटककुलुष कलशाहृतकमलारतशुभमज्जन जलसज्जन भरित निजदुरित हतिनिरत जनसतत निरर निरर्गण निर।